पाठस्य विवरणम्। अस्मिन् पाठे कश्चन वार्तालापः अस्ति। अत्र के वार्तालापं कुर्वन्ति? अत्र हुमा, इन्दरः, फेकनः, रामचरणः, प्रसन्ना च वार्तालापं कुर्वन्ति। ते कस्मिन् विषये वार्तालापं कुर्वन्ति? ते क्रीडा प्रतियोगितायाः विषये वार्तालापं कुर्वन्ति। इदानीं वयमपि तेषां वार्तालापं शृणुमः। हुमा, यूयं कुत्र गच्छथ? हुमा किं पृच्छति? यूयं कुत्र गच्छथ इति हुमा पृच्छति। इन्दरः, वयं विद्यालयं गच्छामः। तदा इन्दरः वदति, वयं सर्वे विद्यालयं गच्छामः। फेकनः, तत्र क्रीडास्पर्धाः सन्ति, वयम् अपि खेलिष्यामः। फेकनः वदति, तत्र अर्थात् विद्यालये क्रीडाप्रतियोगिताः सन्ति, वयम् अपि खेलिष्यामः। वयम् अपि खेलनार्थम् एव गच्छामः इति अर्थः। अत्र स्पर्धा शब्दस्य अर्थः अस्ति प्रतियोगिता। खेलामः इति वर्तमानकालरूपम्, तस्य भविष्यत्कालरूपम् अस्ति खेलिष्यामः इति। वयं भविष्यत्कालरूपं पाठस्य आरम्भे ज्ञातवन्तः। रामचरणः, किं स्पर्धाः केवलं बालकेभ्यः एव? तदा रामचरणः पृच्छति, प्रतियोगिताः केवलं बालकानां कृते वा इति? बालिकानां कृते नास्ति वा इति तस्य प्रश्नस्य आशयः। प्रसन्ना, नहि, बालिकाः अपि खेलिष्यन्ति। रामचरणस्य प्रश्नः कः आसीत्? किं स्पर्धाः केवलं बालकेभ्यः एव इति? तदा प्रसन्ना वदति, केवलं बालकाः न, बालिकाः अपि खेलिष्यन्ति इति अर्थः। बालकेभ्यः इति पदं चतुर्थी विभक्तिः बहुवचनम् अस्ति। अस्य अर्थः बालकानां कृते इति हिंदी भाषायां, बालकों के लिए आंग्ल भाषायां फॉर बॉयज इति। केवलम् इत्युक्ते ओनली, अपि इत्यस्य अर्थः भी, ऑल्सो। खेलन्ति इति वर्तमानकालरूपम्, तस्य भविष्यत्कालरूपम् अस्ति खेलिष्यन्ति इति। रामचरणः, किं यूयं सर्वे एकस्मिन् दले स्तः अथवा पृथक् पृथक् दले? रामचरणः पुनः पृच्छति, यूयं सर्वे समानगणे वा भिन्न भिन्न गणे वा इति। प्रसन्ना रामचरणं वदति। प्रसन्ना, तत्र बालिकाः बालकाः च मिलित्वा खेलिष्यन्ति। तत्र बालिकाः बालकाः च पृथक् खेलिष्यन्ति वा? न, तत्र बालिकाः बालकाः च मिलित्वा खेलिष्यन्ति। एकस्मिन्, एक इति शब्दस्य सप्तमी विभक्तिः। एक शब्दः अपि सर्वनाम शब्दः अस्ति। दलः इत्युक्ते गणः। एकस्मिन् दले इत्युक्ते इन द सेम टीम। पृथक् इत्युक्ते अलग, सेपरेट इति च अर्थः। मिलित्वा इत्युक्ते मिलकर, टुगेदर इति। फेकनः, आम्, बैडमिंटन क्रीडायां मम सहभागिनी जूली अस्ति। बैडमिंटन क्रीडायां फेकनस्य सहभागिनी का अस्ति? बैडमिंटन क्रीडायां फेकनस्य सहभागिनी जूली अस्ति। सहभागिनी इति पदस्य आङ्ग्लशब्दः पार्टनर इति। प्रसन्ना, एतद् अतिरिक्तं कबड्डी, नियुद्धं, क्रिकेटं, पादकन्दुकं, हस्तकन्दुकं, चतुरङ्गः इत्यादयः स्पर्धाः भविष्यन्ति। एतद् अर्थात् बैडमिंटन अतिरिच्य कबड्डी, नियुद्धं, क्रिकेटं, पादकन्दुकं, हस्तकन्दुकं, चतुरङ्गः इत्यादयः प्रतियोगिताः भविष्यन्ति।
अतिरिक्तम् इत्युक्ते अलावा, अपार्ट फ्रॉम इति। नियुद्धं, पादकन्दुकं, हस्तकन्दुकं, चतुरङ्गः एतासां क्रीडानां चित्राणि सन्ति, परिशीलयन्तु, अवगच्छन्तु इत्यादयः इत्युक्ते एंड सो ऑन। भवन्ति इति वर्तमानकालरूपं, भविष्यन्ति इति भविष्यत्कालरूपम्। इन्दरः, हुमे त्वं न क्रीडसि वा? तव भगिनी मम दले क्रीडति। हुमा, नहि, मह्यं चलचित्रं रोचते, परम् अत्र अहं दर्शकरूपेण स्थास्यामि। हुमा वदति, न, अहं क्रीडां न इच्छामि, अहं चलचित्रम् एव इच्छामि, किन्तु अहम् अत्र दर्शकरूपेण अर्थात् प्रेक्षकरूपेण भविष्यामि। भगिनी इत्युक्ते बहन, सिस्टर। रोचते इत्युक्ते प्रियं भवति, अर्थात हिंदी भाषायां अच्छा लगता है इति, आंग्ल भाषायां लाइक इति। परम इत्युक्ते किंतु। मह्यम इत्यस्य अर्थः मेरे लिए, फॉर मी। दर्शक रूपेण इत्युक्ते प्रेक्षक रूपेण, एज अ स्पेक्टेटर। तिष्ठामि इति वर्तमानकालरूपं, स्थास्यामि इति भविष्यत्कालरूपम्। फेकनः, अहो पूरनः कुत्र अस्ति? किं सः कस्यामपि स्पर्धायां प्रतिभागी नास्ति? फेकनः किं पृच्छति? फेकनः पृच्छति पूरनः कुत्र अस्ति? सः कस्याम् अपि प्रतियोगितायां भागं न स्वीकरोति वा इति। कस्यामपि अर्थात कस्याम अपि इति पदविभागः, किसी में भी इति हिंदी भाषायां, इन एनी इति आंग्ल भाषायां च अर्थः। प्रतिभागी इत्युक्ते पार्टिसिपेंट। रामचरणः, सः द्रष्टुं न शक्नोति, तस्मै विद्यालये पठनाय तु विशेषव्यवस्था वर्तते, परं क्रीडायै प्रबन्धः नास्ति। पूरनः प्रतियोगितायां भागं न स्वीकरोति वा? न। किं कारणं? सः अर्थात् पूरनः द्रष्टुं समर्थः नास्ति, सः अन्धः अस्ति। पूरनस्य पठनाय विद्यालये विशेषव्यवस्था अस्ति, किन्तु क्रीडार्थं विशेषव्यवस्था नास्ति। न शक्नोति इत्युक्ते असमर्थः अस्ति, नॉट एबल। वर्तते इत्यस्य अर्थः अस्ति इति। क्रीडायै खेलने के लिए, फॉर प्लेइंग। प्रबन्धः व्यवस्था, अरेंजमेंट। हुमा, अयं कथमपि न न्यायसङ्गतः। पूरनः सक्षमः, परं प्रबन्धस्य अभावात् क्रीडितुं न शक्नोति। हुमा वदति, अयं पूरणसदृशानां कृते क्रीडितुं व्यवस्था नास्ति इत्येषः विषयः उचितः नास्ति। पूरनः समर्थः अस्ति, किन्तु सः क्रीडितुं न शक्नोति, कारणं तदर्थं व्यवस्था नास्ति। अयम् इत्युक्ते एषः। क्रीडितुम् इत्यस्य अर्थः खेलने के लिए, टू प्ले। सक्षमः इत्युक्ते समर्थः, कैपेबल। कथमपि, कथम अपि इति पदविभागः, हिंदी भाषायां किसी तरह से इति। इन एनी वे इति आंग्ल भाषायां च अर्थः। न न्यायसङ्गतः इत्युक्ते अनुचितं, नॉट प्रॉपर इति। अभावात् इत्युक्ते बिकॉज ऑफ एब्सेंस। इन्दरः, अस्माकं तादृशानि अनेकानि मित्राणि सन्ति, वस्तुतः तानि अन्यथा समर्थानि। अस्माकं तादृशानि
अर्थात पूरण सदृशानि अनेकानि मित्राणि सन्ति ते भिन्न प्रकारेण समर्थाः सन्ति। तादृशानि इत्युक्ते तत् समानानि, उस तरह, लाइक दैट इति। अनेकानि इति पदस्य अर्थः अस्ति बहुत, आङ्ग्लभाषायां मेनी इति। वस्तुतः इति पदस्य आङ्ग्लशब्दः इनफैक्ट इति अस्ति। अन्यथा समर्थानि इत्युक्ते भिन्न तरीके से योग्य, डिफरेंटली एबल इति। फेकनः, अतः वयं सर्वे प्राचार्यं मिलामः, तं कथयामः, शीघ्रमेव तेषां कृते व्यवस्था भविष्यति। पूरणसदृशानां कृते क्रीडितुं व्यवस्था नास्ति, किन्तु तादृशाः बहुबालकाः विद्यालये सन्ति। अतः वयं सर्वे प्राचार्यं मिलामः, शीघ्रं तेषां कृते अर्थात अन्यथा समर्थानां कृते व्यवस्था भविष्यति, अर्थात प्राचार्यः व्यवस्थां करिष्यति। अतः इत्युक्ते तस्मात् कारणात्, हिंदी भाषायां इसलिए, आंग्ल भाषायां तो सो इति। शीघ्रमेव, शीघ्रम एव इति पदविभागः। प्राचार्यः इत्युक्ते प्रधानाचार्यः, तम इत्युक्ते उसको, हिम। तेषां कृते इत्युक्ते उनके लिए, फॉर देम। इदानीं पाठः ज्ञातः किल?